वीरः हनूमान् विभीषणस्य पट्टाभिषेकः। राम रावणयोः युद्धं द्रष्टुम् आगताः देवादयः लोककण्टम् अपगतम् इति वदन्तः सन्तोषेण स्वस्थानं गतवन्तः। रामः इन्द्रसारथिं मातलिम् आदरेण सत्कृत्य इन्द्रं प्रति कृतज्ञावचनानि सन्दिश्य तम् इन्द्रलोकं प्रति प्रेषितवान्। अनन्तरं सः लक्ष्मणं सुग्रीवं च आहूय पार्श्वे उपवेशितवान्। लक्ष्मणम् उद्दिश्य उक्तवान् च, लक्ष्मण, विभीषणः लङ्कासिंहासने उपवेशनीयः। शास्त्रोक्तक्रमेण एतस्य निवर्तनार्थं यथायोग्यं व्यवस्थां करोतु इति। लक्ष्मणः वानराणां द्वारा सुवर्णकलशैः समुद्रजलानि आनायितवान्। विविधतीर्थक्षेत्रस्य तीर्थोदकानि अपि आनायितवान्। एवं सर्वसन्नाहः यदा जातः तदा विभीषणं स्वयं नीत्वा सिंहासने उपवेश्य समुद्रजलैः तीर्थजलैः च तस्य अभिषेकं कृतवान्। लङ्कानगरे सुखं शान्तिः च यथा स्थिरतया तिष्ठेत् तथा शासनं करिष्यामि इति प्रतिज्ञां कृतवान् विभीषणः। पौराः राक्षसाः बहवः विभीषणाय विविधानि उपायनानि अर्पितवन्तः। विभीषणः रामलक्ष्मणयोः सहकारं कृतज्ञतापूर्वकं स्मरन् कृतज्ञतासूचकानि विविधानि वस्तूनि तयोः कृते दत्तवान्। तादृशानां वस्तूनां स्वीकारे सर्वथा इच्छा नास्ति रामस्य। तथापि विभीषणः न खेदनीयः इति उद्देशेन मन्दहासपूर्वकं तानि सर्वाणि स्वीकृतवान् सः। एवम् उपायनदानस्वीकरणकार्यक्रमः समाप्तः। अनन्तरं रामः पार्श्वे स्थितं गम्भीरवदनं हनूमन्तम् अग्रे आहूय उक्तवान्, आञ्जनेय, राक्षसराजस्य एतस्य विभीषणस्य अनुमतिं प्राप्य भवान् तत् उद्यानं प्रविश्य सीतां दृष्ट्वा पादौ अभिवन्द्य विजयवार्तां निवेद्य रावणस्य संहारम् अपि निवेद्य अहं लक्ष्मणसुग्रीवादिभिः सकुशलम् अस्मि इति तां निवेदयतु। एवं शुभवार्तां तां निवेद्य तस्याः वार्ता का इति पृष्ट्वा आगत्य मां निवेदयतु इति। रामस्य आज्ञायाः अनुगुणं विभीषणस्य अनुमतिं प्राप्य हनूमान् ततः निर्गतवान्। रावणप्रासादस्य पार्श्वे स्थितस्य उद्यानस्य अन्तः गतवान् सः। तस्मिन् उद्याने वृक्षस्य अधः राक्षसीभिः परिवृता म्लानवदना सीता मौनम् उपविष्टवती आसीत्। हनूमान् सीतायाः समीपं गत्वा भक्त्या नमस्कृत्य स्वस्य नामादिकं निवेद्य विनयेन पार्श्वे स्थितवान्। सीता दर्शनमात्रेण यद्यपि हनूमन्तं न अभिज्ञातवती तथापि हनूमता यदा नामादिकम् उक्तं तदा सर्वं स्मृतवती। पूर्वतनघटनां स्मरन्ती सा आनन्दाश्रूणि स्रावितवती। मन्दहासपूर्वकं हनूमन्तं दृष्टवती च। तस्याः मुखे जातं परिवर्तनं दृष्ट्वा सन्तुष्टः हनूमान् रामस्य सन्देशं निवेदितवान्। आर्ये सीतादेवी, रामः कुशली अस्ति। विभीषणेन सुग्रीवेण च सह संलापं कुर्वन् सः वानराणां मध्ये अस्ति। शत्रुवधं निवेद्य कुशलवार्तां चापि निवेद्य आगच्छतु इति उक्त्वा मां सः प्रेषितवान्। रावणसंहारकार्ये आर्यः विभीषणः बहवः वानराः च विशेषसाहाय्यं कृतवन्तः। लक्ष्मणार्यस्य शौर्यम् अपि युद्धे अपूर्वम् आसीत्। एवं सर्वेषां सहकारेण रावणसंहारः जातः। रामः भवत्याः कुशलवार्तायाः ज्ञाने कुतूहली अस्ति। सः एवं सन्देशं प्रेषितवान् अस्ति, भद्रे, शत्रुसंहारः जातः इत्येतां शुभवार्तां निवेद्य
भवत्याः सन्तोषं वर्धयन् अस्मि। पातिव्रत्य धर्मं जानाति भवती सौभाग्यवशात् कुशलिनी अस्ति। अहं मम पराक्रमस्य बलात् विजयं सम्पादितवान् अस्मि। अतः भवती निश्चिन्ता भवतु। दुःखं परित्यजतु। रावणः मृतः। लङ्कानगरी अस्मद्वशा जाता अस्ति। रावणवधं करिष्यामि एव इत्येषा प्रतिज्ञा मया परिपालिता। विभीषणस्य पट्टाभिषेकः अपि मया प्रतिज्ञातः आसीत्। तदपि सिद्धम् अस्ति इदानीम्। अचिरात् एव विभीषणः भवत्याः समीपम् आगमिष्यति इति। रामदूतः अहं प्रभोः सन्देशं यथास्थितिं निवेदितवान् अस्मि इति। एतानि वचनानि श्रुत्वा सीतादेवी आनन्दाश्रूणि स्रावयन्ती उत्थितवती। किन्तु तस्याः मुखतः एकम् अपि वचनं न निर्गतम्। तस्याः मुखस्य दर्शनात् एव ज्ञायते स्म यत् कञ्चन विषयम् अधिकृत्य सा गाम्भीर्येण चिन्तयन्ती अस्ति इति। अतः पुनरपि उक्तवान् हनुमान्, भद्रे, किं चिन्तयन्ती अस्ति भवती? प्रतिवचनं किमर्थं न दत्तं भवत्याः? सन्तोषवार्तां प्राप्य अपि एतादृशं मौनं किमर्थम् इति। तदा सीता कम्पमानस्वरेण हनुमन्तम् उक्तवती, आर्यपुत्रेण यः विजयः प्राप्तः तं श्रुतवत्याः आनन्दनिर्भरायाः मम मुखात् किमपि वचनं न निर्गतम्। अतिप्रियां वार्तां निवेदितवन्तं भवन्तं केन रूपेण अभिनन्देयम् इत्यपि अहं न जानामि। भवतः कृत्यस्य अनुगुणं दातुं योग्यम् उपायनवस्तु मम समीपे किमपि नास्ति अपि इति। तदा हनुमान् सीतां नमस्कृत्य उक्तवान्, अम्ब, परमानन्दकराणि वचनानि उक्तानि भवत्या। भवत्याः यत् मृदुवचनम् अस्ति तदेव अपूर्वम् उपायनम्। एतां वार्तां निवेदयितुं भवत्या सह वार्तालापं कर्तुं च अवकाशः प्राप्तः यत् तेन अहं नितरां सन्तुष्टः अस्मि। एतेन अहम् आत्मानं धन्यं मन्ये। इतः परं रामं भवतीं च सहैव यदि अहं पश्येयं तर्हि स्वर्गाधिपत्यम् अपि तृणाय भावयेयम्। सहस्थितयोः भवतोः अनुग्रहः प्राप्तव्यः इति मम महती इच्छा इति। अनन्तरं सीता हनूमतः शौर्यं विनयव्यवहारं च बहुधा प्रशंसितवती। एतदनन्तरं हनूमान् सीताम् उक्तवान्, एताः क्रूराः राक्षस्यः भवतीम् एतावत्पर्यन्तं पीडितवत्यः खलु। अतः यदि भवत्याः अनुज्ञा स्यात् तर्हि एताः निर्दयं मारयेयम्। प्रतीकारसाधनार्थम् अनुज्ञां ददातु कृपया इति। हनूमतः अन्तरङ्गं जानाति सीता सान्त्वनस्वरेण उक्तवती, आञ्जनेय, एताः सर्वाः रावणस्य दास्यः। रावणस्य आज्ञा यथा अस्ति तथा व्यवहृतम् एताभिः। याः पराधीनाः भवन्ति ताभिः प्रभोः आज्ञा पालनीया एव खलु भवति। यदि आज्ञा न पाल्येत तर्हि कठोरं दण्डनं प्राप्तव्यं खलु भवेत्। अतः एताभिः कर्तव्यं पालितम्। अतः प्रतीकारबुद्ध्या एतासां पीडनम् अनुचितम् एव भवेत्। एतादृशानि कष्टानि अनुभोक्तव्यानि इति मम ललाटे लिखितम् आसीत्। अतः एतत् सर्वं जातम्। एताः तु निरपराधाः। एतासां विषये मम किञ्चिदपि कोपः नास्ति। यदि राक्षस्यः बुद्ध्या एव मां पीडितवत्यः स्युः तर्हि अपि अहं तु एतासां प्रतिपीडनं न सहे इति। सीतायाः वचनं श्रुत्वा सन्तोषम् अनुभवन् हनुमान्, आर्ये, रामानुगुणा पत्नी भवती। भवती भूदेवी पुत्री इत्यतः भूदेव्याः सहनागुणः भवत्याम् अपि सङ्क्रान्तः अस्ति।
रामं प्रति भवत्याः सन्देशः कः इति वदतु तावत् तं सन्देशं वहन् इतः अहं निर्गमिष्यामि इति उक्तवान्। आर्यपुत्रः रामः यावत् शीघ्रं द्रष्टव्यः इति मम तीव्रा इच्छा इति उक्तवती सीता। एतं सन्देशं वहन् हनूमान् वेगेन रामसमीपं गतवान्। रामं दृष्ट्वा उक्तवान् सः, आर्य, यस्याः निमित्तं भवान् सेतुनिर्माणपूर्वकं समुद्रं लङ्घयित्वा लङ्कां प्राप्य रावणं संहृतवान्, तां सीताम् अहं दृष्ट्वा आगतवान्। विजयवार्तां श्रुत्वा सा महान्तं सन्तोषं प्रकटितवती। रावणं संहृतवतः रामस्य वीराधिवीरस्य लक्ष्मणस्य च दर्शनम् अचिरात् एव करणीयम् इति मम इच्छा इति उक्तवती अस्ति सा इति। एतत् श्रुतवतः रामस्य नेत्राभ्याम् अश्रूणि आगतानि। एतावत्पर्यन्तं रावणसमीपे स्थितायाः सीतायाः स्वीकारः कृतः चेत् लोकः मम उपहासं कुर्यात्। यदि अहं निरपराधिनीं सीतां परित्यजेयं तर्हि मया महत्पापम् आचरितं भवेत्। किं करणीयम् इदानीम् इति चिन्तयन् किञ्चित् कालं मौनं स्थितवान् रामः। सः दीर्घं निश्वसन् समीपस्थं विभीषणम् उक्तवान्, भवान् दासीनां द्वारा सीतायाः अभ्यञ्जनस्नानं कारयित्वा तां चन्दनादिभिः विलिप्ताम् आभरणादिभिः विभूषितां च कृत्वा अत्र आनयतु इति। विभीषणः तत्क्षणे एव अन्तःपुरस्थाः दासीः आहूय आदिष्टवान्। अभ्यञ्जनस्नानानन्तरं सीतां चन्दनादिभिः आभरणादिभिः च अलङ्कृत्य श्रीरामः द्रष्टुम् इच्छति इति सन्देशं निवेद्य अत्र आनयन्तु इति। दासीनां द्वारा रामस्य अपेक्षां श्रुत्वा सीता उक्तवती, अहम् इदानीं यथा अस्मि तथैव रामसमीपं गच्छामि इति। एतत्तु न सम्भवेत्, रामस्य आज्ञा यथा अस्ति तथा करणीयम् इति तां निवेदितवान् विभीषणः। सीता विभीषणस्य वचनम् अङ्गीकृतवती। अनन्तरं दास्यः सीतायाः तैलाभ्यञ्जनस्नानं कारितवत्यः, सुगन्धद्रव्याणां लेपनं कृतवत्यः, दिव्यं पीताम्बरं धारितवत्यः, विविधैः आभरणैः ताम् अलङ्कृतवत्यः। अनन्तरं तां शिबिकायाम् उपवेश्य रामसमीपम् आनीतवत्यः। बहवः राक्षसाः शिबिकाम् अनुसृत्य आगतवन्तः। विभीषणं रामसमीपम् आगत्य विनयेन उक्तवान्, भवतः आज्ञायाः अनुगुणं सीता आनीता अस्ति मया इति। रामः तु चिन्ताक्रान्तः सन् मौनम् उपविष्टः अस्ति। विविधाः विरुद्धाः भावाः तं बाधन्ते स्म। दीर्घकालानन्तरं सीता दृश्यते इति एकत्र सन्तोषः। यदि सीतास्वीकारः अङ्गीक्रियेत तर्हि जनापवादः श्रोतव्यः भवेत् इति आतङ्कः। जनापवादश्रवणभीत्या सीता परित्यक्तव्या अपि भवेत् इति दुःखम् अपि। एवं विविधैः भावैः पीडितः अस्ति रामः। क्षणकालस्य अनन्तरं श्रीरामः मौनमुद्रां परित्यज्य विभीषणम् उक्तवान्, सीताम् अत्र आनयतु इति। तदा विभीषणः तत्रत्यान् वानरान् भल्लूकान् च आदिष्टवान्, इतः भवन्तः अपसरन्तु इति। एतद्दृष्ट्वा रामः विभीषणम् उक्तवान्, एते न परकीयाः अपि तु अस्मदीयाः एव, अतः एतेषाम् अपि प्रेषणं मास्तु। अस्मदीयाः यदि सीतां पश्यन्ति तर्हि न तत्र दोषः इति। विभीषणः क्षमां सम्प्रार्थ्य ततः निर्गत्य सीतां तत्र आनीतवान्। रामस्य वाग्व्यवहारं दृष्ट्वा लक्ष्मणः सुग्रीवः च ज्ञातवन्तौ यत् रामः सीताविषये निर्दयं व्यवहारं कुर्वन् अस्ति इति। रामस्य एषः व्यवहारः घोरं परिणामं जनयेत्
इति अवनमय्य चिन्तयतोः तयोः अन्तरङ्गे भीतिः उत्पन्ना। विभीषणम् अनुसृत्य आगता सीता बहूनाम् उपस्थित्या लज्जाम् अनुभवन्ती शरीरं ह्रस्वीकृत्य शिरः अवनमय्य म्लानवदना रामस्य पुरतः स्थितवती। परितः बहवः सन्ति इत्यतः भावं प्रकटयितुं न शक्नोति सा। किन्तु भावान् निग्रहीतुम् अपि तस्याः सामर्थ्यं नास्ति। अतः आञ्चलेन मुखम् आवृत्य अश्रूणि स्रावयन्ती सा चीत्कारमिश्रितेन स्वरेण उक्तवती, आर्यपुत्र इति। चिरकालानन्तरं पतिं पश्यन्त्याः तस्याः अन्तरङ्गे सन्तोषतरङ्गाः अपि आसन्। रामः सीतां दृष्ट्वा सन्तोषादिकं भावं किमपि अप्रकटयन् गाम्भीर्येण उक्तवान्, सीते, युद्धे शत्रुं संहृत्य जयं प्राप्य भवतीं बन्धविमुक्तां कुर्वन् अहं मम शक्तिं निरूपितवान्। मम यत् अवमाननं जातं तस्य प्रतीकारं साधितवान्। मम प्रयत्नः सफलः जातः। रावणेन भवती अपहृता यत् तेन मम अपमाननं जातम् आसीत्, तदर्थम् अहं शत्रुं संहृतवान्। अपमानकलङ्कतः मुक्तः जातः च। मया या प्रतिज्ञा कृता आसीत् सा पालिता। हनूमता समुद्रलङ्घनं कृतं यत्, लङ्काप्रवेशः कृतः यत्, तत् सफलं जातम्। सुग्रीवेण मम साहाय्यं कृतं यत्, तत् अपि सफलं जातम्। मयि विश्वस्य विभीषणः मम पक्षम् आश्रितवान् यत्, तदपि सफलं जातम्। एतावता अपि रामस्य मुखात् सीताविषये प्रीतिद्योतकम् अनुरागद्योतकं वा एकं वचनम् अपि न निर्गतम् आसीत्। अतः सीतायाः दुःखं प्रवृद्धम्। सा दुःखं निरोद्धुम् अशक्नुवती अश्रूणि स्रावितवती। सीतायाः अश्रूणि दृष्टवतः रामस्य कोपः द्विगुणितः जातः। सः क्रोधेन सीतां पश्यन् उक्तवान्, सीते, अवमानितेन यद्यत् करणीयं तत्सर्वं कृतं मया, किन्तु एतत् सर्वं भवत्याः निमित्तं न कृतं मया। राक्षसकुले वासं कृतवत्याः भवत्याः सदाचारनिष्ठता नष्टा। अतः अहं भवतीं परिग्रहीतुं न शक्नोमि। पराक्रमी स्वाभिमानी च पुरुषः परपुरुषाश्रये दीर्घकालं वासं कृतवतीं महिलां कथं वा परिग्रहीतुं शक्नुयात्? अतः भवत्यै अनुज्ञा दीयते मया। यत्र इष्यते तत्र गन्तुम् अर्हति भवती। रावणस्य अधीना आसीत् भवती। स्वसौन्दर्येण भवती रावणम् आकृष्टवती तोषितवती च। अतः रावणस्य दृष्टेः स्पर्शात् भवती मलिना अस्ति। एतादृशीं मलिनां भवतीं महाकुले जातः अहं कथं वा परिग्रहीतुं शक्नुयाम्? भवत्याः विषये मम प्रीतिः नष्टा। अतः भवती यथा इच्छति तथा करोतु। बहुविचिन्त्य एतत् वचनं वदन् अस्मि अहम्। यदि लक्ष्मणः भवत्यै रोचेत तर्हि तेन सह वसतु भवती, अथवा भरतः रोचते चेत् तेन सह वा निवसतु। यत्र सुखं प्राप्यते इति भवती भावयति तत्र वसतु। आपद्गता भवती रक्षणीया आसीत् मया। तत्कृतं क्षत्रियधर्मः पालितः। किन्तु इतः परं मया सह स्थातुं न अर्हति भवती इति। कठोरवचनानि सीतया इतः पूर्वं विरलतया एव श्रुतानि आसन्। दीर्घकालं यावत् दुष्टपीडादिकम् अनुभूय इदानीं प्रियवचनानि श्रूयन्ते इति निरीक्षया आगतया सीतया कर्णकठोराणि वाक्यानि श्रोतव्यानि अभवन्। व्याधदर्शनात् भीता हरिणी इव जाता सा। असहाया अबला सा ऋते अश्रुश्रवणात् किम् अन्यत् कुर्यात्? आहो कष्टकरी स्थितिः सीतायाः अनुवर्तते।